प्रणमे सरसादेवं गौरीपुत्रं विनायकं भक्तावासं समरेण नित्यम् आजुष्कामार्थसिद्धे प्रथमकरतुण्डं च एकदन्तं द्वितीयकं तृतीयं किशुणपिङ्गाख्यं गजभक्तं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवम बालचन्द्रं च दशमधुविनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसन्ध्यं या पठे नर नाजभिघ्नं भयं तस्य सरसिद्धे च जायते विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षड्भिर्मासै फलं लभेत् संवत्सरण सिद्धिं च लभते न अत्र संशयः अष्टाभ्यो ब्राह्मणेभ्यः च लिखित्वा यः समर्पयेत् तस्य विद्याभेद सर्वा गणेशस्य प्रसादतः ओम विघ्नहर्ता श्री गणेशाय नमः ओम संकटनाशन श्री गणेशाय नमः।